वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां सर्वेषामपि स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ भगोलायां सहायकाचार्यरूपेण व्याकरण विभागे कार्यं करोमि। अद्य भवतां पुरस्तात् ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषाम् अधिकृत्य अध्यापयिष्यामि। इयञ्च परिभाषा तदन्तविधेः निषेधिका भवति। एवञ्च अस्यां परिभाषायां मुख्याः अंशाः भवन्ति ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषायाः का वा आवश्यकता, तेन यत्र तदन्तविधेः स्वीकारात् दोषाः प्रसज्यन्ते तत्र अनया परिभाषया दोषाणां परिमार्जनं कथं भवति, अनन्तरं परिभाषायाः अस्याः मूलं किम्, अस्याः प्रवृत्तिस्थलानि, अस्याः परिभाषायाः ज्ञापकम् इत्येते अंशाः अत्र मुख्यांशाः भवन्ति। एतत् सर्वं विस्तरेण वयम् अस्मिन् पाठे विचारयामः। इतः पूर्वं पठितासु परिभाषासु निरूपितं यत् येन विधिस्तदन्तस्य इति सूत्रबलात् पदम् अंगं प्रातिपदिकञ्च विशेषीकृत्य पदाधिकारे अंगाधिकारे प्रातिपदिकाधिकारे च तदन्तविधिर्भवति इति। येन विधिस्तदन्तस्य इति सूत्रार्थो भवति विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य। तेन प्रातिपदिकाधिकारः यत्र वर्तते तत्र प्रातिपदिकं विशेष्यं भवति। तत्तत् सूत्रे उच्चरित आनुपूर्वी विशिष्टं प्रातिपदिकञ्च विशेषणं भवति। तथा सति सूत्रानुसारेण यद्यद् आनुपूर्वी विशिष्टं प्रातिपदिकं विशेषणीकृतं तत्र तस्य प्रातिपदिकस्य यत्कार्यं विहितं तत् आनुपूर्वी विशिष्टान्तस्यापि भवति इति तदेव तदन्तविधेः अर्थः प्रकृते। एवं प्रातिपदिकाधिकारे तदन्तविधि स्वीकारात् अनपेक्षितस्थलेष्वपि तदन्तविधेः प्रसक्तेः क्वचित् दोषो जायते। अतः तद्दोषवारणाय तदन्तविधिनिषेधिका परिभाषा पठिता ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। अनया परिभाषया तदन्तविधौ प्रसक्तः दोषः कथं परिह्रियते, अस्याः का वा आवश्यकता, एतत् अधुना विचारयामः। यथा येन विधिस्तदन्तस्य इति सूत्रेण विशेषणं तदन्तस्य संज्ञा स्यात् इत्युच्यते, तेन गर्गादिभ्यो यञ् इति सूत्रे प्रातिपदिकाधिकारः अनुवर्तते। तस्मात् येन विधिस्तदन्तस्य इति सूत्रबलात् प्रातिपदिकं विशेषीकृत्य सूत्रोपात्तानि गर्गादि प्रातिपदिकानि विशेषणीकृत्य यदा तदन्तविधिः क्रियते तदा सूत्रार्थः एवं भवति गर्गाद्यन्त प्रातिपदिकात् यञ् स्यादिति। तथा सति गर्गादि प्रातिपदिकेभ्यः विधीयमानः यञ् प्रत्ययः गर्गाद्यन्तेभ्यः परमगर्गादि प्रातिपदिकेभ्योऽपि अतिप्रसक्तः भवेत्। अनेन अनिष्टस्थलेपि सूत्रप्रवृत्तौ दोषः स्यात्। अतः तद्दोषवारणाय तदन्तविधेः निषेधिका इयं परिभाषा आरब्धा ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। अस्याः परिभाषायाः अर्थः एवं भवति यत्र सूत्रे यस्य प्रातिपदिकस्य विशिष्टरूपेण ग्रहणं कृतं तत्र विशेषणीभूत प्रातिपदिकेन तदन्तविधिर्न भवति इति। एवंच अयं यः परिभाषार्थः अस्माभिः वर्णितः तस्य समन्वयं पश्यामः। यथा प्रकृते गर्गादिभ्यो यञ् इत्यत्र परमगर्गादिभ्यः अपि यञ् स्यादिति दोषः आपादितः खलु। तत्र गर्गादिभ्यो यञ् इति सूत्रे गर्गादिभ्यः इति विशिष्य गृहीतम्। अतः तेन विशेषणीभूतेन परमगर्ग इति प्रातिपदिकेन तदन्तविधेः निषेधात् गर्गादिभ्यः विधीयमानः यञ् प्रत्ययः गर्गाद्यन्तात् परमगर्ग इति प्रातिपदिकात् न भवति।
तेन परमगर्गशब्दात् यञ् न भविष्यति इति दोषः वार्यते। सम्प्रति अस्याः परिभाषायाः किं मूलं, किञ्च अस्याः प्रवृत्तिस्थलम् इति प्रतिपादयामः। येन विधिस्तदन्तस्य इति सूत्रे भाष्ये परिभाषेयं समासप्रत्ययविधौ प्रतिषेधः उगिद्वर्णग्रहणवर्ज्यम् इति वार्तिकस्थसमासांशं विहाय शेषस्य प्रत्ययांशस्य अनुवादमात्रम् इत्युक्तम्। न तु अपूर्वा परिभाषा कापि इयम्। अतएव इयं तत्रैव तदन्तविधेः निषेधं करोति यत्र प्रत्ययविधिर्वर्तते। प्रत्ययविधिं विहाय अन्यस्मिन् विधौ कर्तव्ये इयं न प्रवर्तते। अतः अन्यत्र तु तदन्तविधिः भवत्येव। यदस्माभिः अधुना उक्तं प्रत्ययविधिं विहाय अन्यस्मिन् विधौ कर्तव्ये इयं न प्रवर्तते, अन्यत्र तु तदन्तविधिः भवति, एवञ्च प्रत्ययविधिस्थले एव इयं प्रवर्तते इत्यत्र किं प्रमाणम् इत्युक्ते तन्निरूपयामः। तत्र येन विधिस्तदन्तस्य इति सूत्रभाष्ये प्रत्ययविधि भिन्न दीर्घविधौ तदन्तविधेः स्वसा परमस्वसा इत्याद्युदाहरणानि दत्तानि। अप्तृन् तृच स्वसृनप्तृ नेष्टृ त्वष्टृ क्षत्रु होतृ पोतृ प्रशास्त्रूणाम् इति सूत्रे इति उपधा दीर्घविधायक सूत्रे स्वस्रादीनां प्रातिपदिकानां विशिष्य ग्रहणे अपि ग्रह्यमाणेन स्वस्र इति प्रातिपदिकेन विशेषणीभूतेन यदि तदन्तविधिः न स्यात् तर्हि स्वस्त्रशब्दस्य विधीयमानः उपदादीर्घः परमस्वस्त्रशब्दस्य न स्यात्। एवञ्च प्रत्ययविधि भिन्न दीर्घविधौ तदन्तविधेः प्रवृत्तेरेव येन विधिस्तदन्तस्य इति सूत्रभाष्योक्तानि स्वसा परमस्वसा इत्याद्युदाहरणानि संगतानि भवन्ति। एवञ्च यत्र प्रत्ययविधिः तत्र तदन्तविधिनिषेधः इति फलितं। यत्र तु प्रत्ययविधि भिन्नविधिः तत्र न तदन्तविधिनिषेधः इत्यपि आयातं। तेन प्रत्ययविधि भिन्नविधिस्थले तदन्तविधि भवत्येवेति प्रक्रियया इतोपि स्पष्टं भविष्यति। परमस्वसा इत्यत्र इत्थं प्रक्रिया। परमा च असौ स्वसा इति लौकिकविग्रहे परमा सु स्वसृ सु इति अलौकिकविग्रहे सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः इति सूत्रेण कर्मधारय समासे कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां सुपोधातु प्रातिपदिकयोः इति सूत्रेण सुब्लुकि परमा स्वस्रु इति जाते प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण सन्महत् परम इत्यादि समासविधायक सूत्रे परमशब्दस्य प्रथमान्ततया निर्दिष्टत्वात् तस्य उपसर्जन संज्ञायाम् उपसर्जनं पूर्वम् इति सूत्रेण परमाशब्दस्य पूर्वनिपाते परमा स्वस्रु इति जाते स्त्रियाः पुंवद्भाषित पुंसकादनु समानाधिकरणे स्त्रियाम् अपूर्णि प्रियादिषु इति सूत्रेण परमा इत्यस्य पुंवद्भावे परम इति कृते परमस्वस्रु इति समस्तात् समासत्वात् कृत्तद्धित समासाश्च इति सूत्रेण पुनः प्रातिपदिकसंज्ञायां प्रथमा विभक्तौ एकवचन विवक्षायां स्वोत्समोषष्ठाभ्यां ञसिभ्यां ज्ञोस्सुप् इति सूत्रेण सुप्रत्यये अनुबंधलोपे परमस्वस्रु स इति जाते ऋतोञ् सर्वनाम स्थानयोः ञौ सर्वनाम स्थाने च परे ऋदन्ताङ्गस्य गुणस्यादित्यर्थकेन सूत्रेण परमस्वस्रु इति ऋदन्ताङ्गस्य गुणे प्राप्ते ऋदुषनस पुरुदंशो अनेहसाञ्च इति सूत्रेण ऋदन्तानाम् उशनसादीनाञ्च अनङ् स्यात् असम्बुद्धौ सौ परे इत्यर्थकरणात् अनेन परमस्वस्रुशब्दस्य ऋकारस्य अनङ्गादेशे अनुबन्धलोपे परमस्वस्सु अन् स इति जाते अप्तृन्तृच् स्वस्रुनप्तृ नेष्टृ त्वष्टृ क्षत्रु होतृ पोतृ प्रशास्त्रूणाम् इति सूत्रेण असम्बुद्धौ सर्वनाम स्थाने परे उपधा दीर्घे परमस्वसान् सु इति जाते हलन्यादिना सस्यलोपे नलोपः प्रातिपदिकान्तस्य इत्यनेन नलोपे परमस्वसा इति सिद्ध्यति। यदि प्रत्ययविधि भिन्न दीर्घविधौ अपि
तदन्तविधिनिषेधः स्यात् तर्हि परमस्वसा इति शब्दे दीर्घः न स्यात्। अधुना प्रत्ययविधि स्थले एव इयं प्रवर्तते, एतत् प्रवृत्तौ तत्र प्रमाणान्तरं प्रस्तूयते यत् परिभाषेयं समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकस्थ समासांशं विहाय शेषस्य प्रत्ययांशस्य अनुवादमात्रं न तु अपूर्ववचनम् इति स्वीकारादेव येन विधिस्तदन्तस्य इति तदन्तविधिसूत्रभाष्ये समासप्रत्ययविधौ प्रतिषेधः इति तदन्तविधिनिषेधवचनमिव ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति अस्याः परिभाषायाः पृथक् कथनं न कृतं भाष्यकृता। यदि इयं पूर्वोक्तवार्तिकस्य अनुवादमात्रं न स्यात् तर्हि समासप्रत्ययविधौ प्रतिषेधः इति निषेधवचनमिव ग्रहणवता इत्यादि निषेधवचनमपि पृथक्तया अवश्यं कृतं स्यात्। तस्मात् स्पष्टमिदं यत् वार्तिकस्य प्रत्ययांशस्य अनुवादमात्रमिदं न तु अपूर्ववचनम्। अतः तदन्तविधेः निषेधिका इयम् इत्यपि फलितम्। सम्प्रति वार्तिकस्थ प्रत्ययविधि निषेधांशस्य परिभाषायाश्च समानविषयकत्वम् अस्ति इत्यत्र किं प्रमाणम् इति पृष्टे एवं कथ्यते यत् समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकस्य प्रत्ययांशनिषेधः प्रकृतपरिभाषा च तत्तद्रूपेण गृहीतप्रातिपदिकसूत्रे एव प्रवर्तेते। गृहीतप्रातिपदिकसूत्रं नाम गृहीतं प्रातिपदिकं यस्मिन् तद् गृहीतप्रातिपदिकम् अन्यपदार्थः अत्र सूत्रं गृहीतप्रातिपदिकञ्च तत्सूत्रञ्च गृहीतप्रातिपदिकसूत्रम्। गृहीतमित्युक्ते विशिष्टरूपेण उच्चारितम् इत्यर्थः। तेन एते उभे अपि समानविषयके एव, अर्थात् वार्तिकस्थप्रत्ययविधिनिषेधः प्रकृतपरिभाषा च तत्रैव प्रवर्तेते यत्र सूत्रे विशिष्य तत्तद्रूपेण प्रातिपदिकस्य ग्रहणं कृतं वर्तते। तत्रैव च वार्तिकस्थप्रत्ययविधिनिषेधस्य प्रकृतपरिभाषायाश्च प्रवृत्तिरिति उभयोः समानविषयकत्वमपि फलितम्। एवमेव उगिद्वर्णग्रहणवर्जम् इति निषेधोऽपि प्रत्ययांश अनुवादक एव न तु तदपि किंचित् अपूर्ववचनम्। इदं सर्वम् असमासे निष्कादिभ्य इति सूत्रभाष्ये ध्वनितम्। तत्र असमासे निष्कादिभ्य सूत्रभाष्ये किमुक्तं ततः प्राक् तत्सूत्रसम्बद्धां प्रक्रियाम् उदाहरणस्य प्रक्रियां जानीमः। निष्केण क्रीतं नैष्किकम् इत्यत्र निष्कशब्दात् असमासे निष्कादिभ्य इति सूत्रेण ठकि तस्य ठस्येकः इत्यनेन इकादेशे निष्क इक इति जाते यचिभम् इति सूत्रेण प्रत्यये परे पूर्वस्य भसंज्ञायां यस्येति च इति सूत्रेण निष्कशब्दस्य अन्त्यस्य अकारस्य लोपे निष्क इक इति जाते किति च इति सूत्रेण आदिवृद्धौ नैष्किक इति जाते तद्धितान्तत्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा विभक्तौ एकवचन विवक्षायां सुप्रत्यये नैष्किक सु इति दशायाम् अतोमिति सूत्रेण सोः अमादेशे अमिपूर्वः इति सूत्रेण पूर्वरूपे नैष्किकम् इति सिद्धं भवति। एवमेव परमनिष्केण क्रीतं परमनैष्किकम् इत्यत्र परमनिष्कशब्दात् प्राग्वतेष्ठञ् इति सूत्रेण ठञ् प्रत्यये तस्य ठस्येकः इत्यनेन इकादेशे परमनिष्क इक इति जाते यचिभम् इति सूत्रेण भसंज्ञायां यस्येति च इति सूत्रेण परमनिष्कशब्दस्य अन्त्यस्य अकारस्य लोपे किति च इति प्राप्ताम् आदिवृद्धिं बाधित्वा परिमाणान्तस्य असंज्ञाषाणयोः इत्यनेन उत्तरपदवृद्धौ परमनैष्किक इति जाते तद्धितान्तत्वात् कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा विभक्तौ एकवचन विवक्षायां सुप्रत्यये परमनैष्किकसु इति जाते अतोम् इति सूत्रेण सोः अमादेशे अभिपूर्वः इति सूत्रेण पूर्वरूपे परमनैष्किकम् इति सिद्धं भवति।
तत्र उभयोरपि समानविषयकत्वम् इति असमासे निष्कादिभ्य इति सूत्रे भाष्ये ध्वनितम् इति यदुक्तं तत्र ध्वननप्रकारः कथम् इति अधुना ज्ञास्यामः। तत्र भाष्ये इत्थं विचारितम् असमासे निष्कादिभ्यः इत्यनेन निष्कादिभ्यः असमासे ठग् विधीयते आर्हियेषु अर्थेषु। समासे तु ठञ् भवति। तत्र सूत्रे परमनिष्कशब्दात् विशिष्टात् ठक् प्रत्यय वारणाय असमासग्रहणम् अनावश्यकम्। यतः ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषया अत्र तदन्तविधि निषेधो भविष्यति। तेन परमनिष्क इत्यादि समासस्थले ठकः प्राप्तिरेव नास्ति। तस्मात् समासस्थले ठग्वारणाय कृतः असमासग्रहणं व्यर्थं सत् परिभाषामिमां ज्ञापयति। तस्मात् समासस्थले ठग्वारणाय कृतः असमासग्रहणं व्यर्थं सत् ज्ञापयति यत् इतः प्राग्वतेष्ठञ् इत्यत्र तदन्तविधेः निषेधो न भवति इति। ततः भाष्यकारेण नैतदस्ति प्रयोजनं ग्रहणवता प्रातिपदिकेन तदन्तविधिः प्रतिषिध्यते न च ठञ् विधौ काचित् प्रकृति गृह्यते इति शंका कृता। अर्थात ठञ् विधौ काचित् प्रकृतिः प्रातिपदिकं वा विशिष्टरूपेण न गृह्यते। तस्मात् तत्र ग्रहणवता इति निषेधस्य प्राप्तिरेव नास्ति। तर्हि ज्ञापनस्य किं फलम् इति चेत् पूर्वोक्तशङ्कायाः एवम् उत्तरम् इदं तर्हि प्रयोजनम् आर्हादगोपुच्छसंख्यापरिमाणात् ठक् परमगोपुच्छेन क्रीतं पारमगोपुच्छिकम् अत्र तदन्तविधिः सिद्धो भवति इति प्रयोजनान्तरं प्रदर्शितं भाष्ये। यदि ग्रहणवता इति निषेध एव विशिष्य गृहीतप्रातिपदिकसूत्रे प्रवर्तते, समासप्रत्ययविधौ इति निषेधस्तु सर्वसाधारण्येन प्रवर्तते चेत् प्राग्वतेष्ठञ् इत्यत्र तदन्तविधिः न स्यात्। तथा च तदन्तविधिः साधनाय असमासग्रहणज्ञापकं सार्थकमेव भवति। तर्हि नैतदस्ति प्रयोजनम् इत्युक्त्वा इदं तर्हि प्रयोजनम् आर्हादगोपुच्छसंख्यापरिमाणात् ठक् इत्यादि प्रयोजनान्तरप्रदर्शनभाष्यकारस्य असङ्गतमेव स्यात्। अनेन इदं सिद्धं भवति यत् ग्रहणवता इति निषेधस्य इव समासप्रत्ययविधौ इति निषेधोऽपि प्रातिपदिकविशेषग्रहणे एव प्रवर्तते। अधुना अस्याः परिभाषायाः किं ज्ञापकम् इति पश्यामः। अस्याः परिभाषायाः ज्ञापकं भवति सपूर्वाच्च इति सूत्रम्। अन्यथा पूर्वादिनिः इत्यत्र तदन्तविधिना सिद्धे किं तेन इति ग्रन्थकारः कथयति। तत्र आदौ सूत्रसम्बद्धप्रक्रियां ज्ञात्वा ततः पूर्वोक्तस्य आशयं विवृणुमः। तत्र पूर्वी इति प्रथमस्य उदाहरणं। पूर्वं कृतम् अनेन इत्यर्थे पूर्वशब्दात् पूर्वादिनिः इति सूत्रेण इनि प्रत्यये पूर्व इन् इति जाते यचिभम् इति सूत्रेण भसंज्ञायां यस्येति च इति सूत्रेण पूर्वशब्दस्य अन्त्यस्य अकारस्य लोपे पूर्व इन् इति जाते तद्धितान्तत्वात् कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां प्रथमा विभक्तौ एकवचन विवक्षायां सुप्रत्यये पूर्विन् सु इति जाते सर्वनाम स्थाने च संबुद्धौ इति सूत्रेण उपधादीर्घे पूर्वीन् सु इति जाते हल्ङ्याभ्यो दीर्घात् सूतिस्य प्रक्तं हल् इति सूत्रेण सस्यलोपे नलोप प्रातिपदिकान्तस्य इत्यनेन नलोपे पूर्वी इति सिद्ध्यति। द्वितीयस्य उदाहरणं भवति कृतपूर्वी कटं। कटः पूर्वं कृतः अनेन इत्यर्थे आदौ पूर्वमिति क्रियाविशेषणेन कृतशब्दस्य सुप्सुपा इति समासे कृतपूर्वशब्दात् सपूर्वाच्च इति सूत्रेण इनि प्रत्यये कृतपूर्व इन् इति जाते यचिभम् इति सूत्रेण भसंज्ञायां यस्येति च इति सूत्रेण कृतपूर्वशब्दस्य अन्त्यस्य अकारस्य लोपे कृतपूर्व इन् इति जाते तद्धितान्तत्वात् कृत्तद्धितसमासाश्च इति सूत्रेण
प्रातिपदिकसंज्ञायां प्रथमा विभक्तौ एकवचनविवक्षायां सुप्रत्यये कृतपूर्विन् सु इति जाते सर्वनामस्थाने च संबुद्धौ इति सूत्रेण उपधा दीर्घे कृतपूर्वीन् सु इति जाते हलञ्जाभ्यो दीर्घात् सुतिस्य प्रक्तं हल इति सूत्रेण सस्यलोपे नलोप प्रातिपदिकान्तस्य इत्यनेन नलोपे कृतपूर्वी इति सिद्ध्यति। एवञ्च प्रक्रियया स्पष्टं यत् पूर्वादिनिः इति सूत्रं कृतमनेन इत्यर्थे पूर्वशब्दात् इनि प्रत्ययं विदिधाति। सपूर्वाच्च इति सूत्रं तु विद्यमानपूर्वान् नाम पूर्वशब्दान्तात् इनिं विदधाति। अत्र पूर्वादिनिः इत्यत्र तदन्तविधिनैव कृतपूर्वशब्दात् इनिः कर्तुं शक्यते। तर्हि पूर्वादिनिः इत्यनेनैव इनि प्रत्यये सिद्धे सपूर्वाच्च इति सूत्रं व्यर्थम्। एवं सूत्रमिदं व्यर्थं सत् परिभाषामिमां ज्ञापयति यद् ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। यदा इयं परिभाषा वर्तते तदा पूर्वादिनिः इति सूत्रे पूर्व इति प्रातिपदिकस्य विशिष्य ग्रहणात् तदन्तविधेः अभावे कृतपूर्वशब्दात् इनिः न सिद्ध्यति। तदर्थं सपूर्वाच्च इति पृथक् सूत्रम् आवश्यकम्। इदमत्र ज्ञातव्यम्। ज्ञापकं सर्वदा सोपानचतुष्टयेन युक्तं भवेत् चेदैव तज्ज्ञापकं सम्यगिति मन्यते। अर्थात् यत्र ज्ञापकम् उच्यते तत्र सोपानचतुष्टये तस्य समन्वयः भवति चेदेव तज्ज्ञापकं सम्यक् इति शास्त्रकाराणाम् आशयः। किं तत् सोपानचतुष्टयम् इत्युक्ते पुरतो वैयर्थ्यं, पश्चात् यत्किञ्चिदर्थकल्पनं, स्वांशे चारितार्थ्यम्, अन्यत्र फलम् इति। प्रकृते एतेषां समन्वयं पश्यामः। तथा हि पूर्वादिनिः इत्यनेनैव कृतपूर्वशब्दात् इनि प्रत्यये सिद्धे सपूर्वाच्च इति सूत्रं व्यर्थम् इति पुरतः वैयर्थ्यम्। व्यर्थं सत् तत्सूत्रं ज्ञापयति इत्युक्ते किञ्चिदर्थं कल्पयति यत् ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति। इत्थम् एतादृश अर्थकल्पने यदा यत्र सूत्रे पूर्वादिनिः इति सूत्रे विशिष्य प्रातिपदिकं गृहीतं, पूर्व इति प्रातिपदिकं गृहीतं, तत्र तदन्तविधिः नास्ति इति स्वीकारात् पूर्वान्तशब्दात् कृतपूर्व इत्यस्मात् इत्यर्थः इनिः न सिद्ध्यति। अतः सपूर्वाच्च इति सूत्रमपेक्षितं। नाम अस्य सूत्रस्य स्वांशे चारितार्थ्यम् आयातम्। अन्यत्र फलं तु गर्गादिभ्यो यञ् इति सूत्रे गर्ग इति प्रातिपदिकस्य विशिष्य ग्रहणात् गर्गान्तात् परमगर्गशब्दात् गर्गादिभ्यः यञ् इति यञः वारणम् इत्येतावता ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषा विषयः समाप्तः। अधुना अस्याः परिभाषायाः ये विषयाः ये विचाराः भवतां पुरतः उपस्थापिताः तेषां संग्रहेण पुनः कथनम् अधुना क्रियते। येन विधिस्तदन्तस्य इति सूत्रबलात् प्रातिपदिकाधिकारे प्रातिपदिकं विशेष्यीकृत्य तत्तत् सूत्रोपात्त आनुपूर्वी विशिष्ट प्रातिपदिकं च विशेषणीकरणेन प्रातिपदिकाधिकारे तदन्तविधिना प्रातिपदिकस्य विधीयमानं कार्यं तत् प्रातिपदिकान्तस्यापि प्राप्नोति। तथा सति गर्गादिभ्यो यञ् इति गर्गादिप्रातिपदिकाद् विधीयमानः यञ् गर्गाद्यन्तेभ्यः परमगर्गादिभ्योऽपि स्यात्। तच्च अनिष्टम् अतस्तद्वारणाय ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषा आरब्धा। परिभाषार्थस्तु एवं निरूपितः आसीत् यत्र सूत्रे यस्य प्रातिपदिकस्य विशिष्टरूपेण ग्रहणं कृतं तत्र विशेषणीभूत प्रातिपदिकेन तदन्तविधिर्न भवति इति। एवञ्च परिभाषा आरम्भेण विशिष्टरूपेण गृहीतस्य गर्ग इति प्रातिपदिकस्य यञ् विधिः तद्विशेषणीभूतः परमगर्ग इति गर्गान्त प्रातिपदिकात् न भवति इति प्रसक्तः दोषः वार्यते। वस्तुतः इयं
परिभाषा येन विधिस्तदन्तस्य इति सूत्रभाष्ये पठितस्य समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकस्य प्रत्ययांशस्य अनुवादिका न तु अपूर्ववचनं किमपि। तेन अस्याः प्रवृत्तिस्थलमपि तत्रैव भवति यत्र प्रत्ययविधि प्रवर्तते। प्रत्ययविधि भिन्नस्थले तु तदन्तविधि भवत्यैव। अतएव भाष्ये स्वसा परमस्वसा इत्यादीनि उदाहरणानि संगतानि भवन्ति। तत्र प्रत्ययविधिः नास्ति, तत्र दीर्घविधिः भवति। अतः एवमेव वार्तिकस्थ प्रत्ययांशेन प्रत्ययविधौ तदन्तविधिनिषेधे तत्तद्रूपेण गृहीतप्रातिपदिकसूत्रे एव इयं प्रवर्तते इत्यपि निरूपितम्। इदञ्च असमासे निष्कादिभ्य इति सूत्रभाष्ये ध्वनितम्। अस्याः ज्ञापकं भवति सपूर्वाच्य इति सूत्रम्। तद्यथा पूर्वादिनिः इत्यत्र तदन्तविधिनैव कृतपूर्वी इत्यादिषु इनिः सिद्धे तत्सूत्रं व्यर्थम्। अतः व्यर्थं सत् सपूर्वाच्य इति सूत्रं परिभाषायाः ज्ञापकं भवति। ज्ञापितायां तु परिभाषायां पूर्वादिनिः इत्यत्र तदन्तविध्यभावे कृतपूर्वी इत्यादीनि न सिद्ध्यन्ति इति तदर्थं सपूर्वाच्य इति स्वांशे चरितार्थम् इत्येते अंशाः विस्तरेण अस्मिन् पाठे विचारिताः। अनया रीत्या अयं पाठः समाप्तः। शुभमस्तु।